परस्पर विरोधिन्योरेक संशय दुर्लभम संगतम श्री सरस्वत्योर्भूयादुद्भूतये सताम। सुहृद दर्शकानां श्रिया सिक्तायाः सारस्वत प्रयासैः च स्निग्धायाः वार्तावल्याः अभिनवम् अंकमादाय उपस्थितः अभिवादये अहं नारायणदत्तः संस्कृतोपासकान्। पुनरपि सारस्वतं संस्कृतं सेवितुं श्रियं च समभिलक्ष्य समुपस्थिताः वयम्। अहं च गवीषद्विवेदी अपि अभिनन्दामि संस्कृतसुरभिसम्पृक्तान् सर्वान् सहृदय दर्शकान्। दर्शकाः बहुविध सदुपदेश संयुतानि भावसंभृतानि हि भवन्ति संस्कृत वाङ्मयस्थानि सुभाषितानि यानि प्रेरयन्ति सर्वान् जीवनोपलब्ध्यादीनां समर्जनाय। शीलं परहितासक्तिः अनुत्सेकः क्षमा धृतिः अलोभश्चेति विद्यायाः परिपाकोज्ज्वलं फलम्। शील, परोपकार, विनय, क्षमा, धैर्य और अलोभ ये सभी विद्या की पूर्णता के उज्जवल फल हैं। Modesty, benevolence, humility, forgiveness, patience, and non-greed. All these are the bright fruits of the perfection of knowledge. सुविचारितैः सुभाषितैः अथ सुचरितैः च प्रकल्पैः समजस्वरूपं परित्यजति समाजः इति तु ध्रुवम्। सत्यं सुविचारितानि अथ सुचरितानि च कृत्यादीनि एव भवन्ति प्रतिष्ठितानि जगति एतद् ननु कः न जानीयात्। उचितमेव, परं सुचरितैः सुकृत्यैः सहैव कृत्यादीनि अन्यानि अपि परिभाषयन्ति संसारस्वरूपम्। अतएव सर्वविधं सांसारिकं कृत्यं यथा विषयं यथा संक्षेपं यथा क्रमं च प्रस्तोतुं कल्पन्ते अस्मदीयाः साप्ताहिक्यः प्रवाहिवार्ताः। प्रधानमंत्री नरेंद्र मोदी जनजातीय गौरव दिवसावसरे 68 रूप्यकाणां विभिन्नानां परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। भगवतः बिरसा मुण्डा इत्यस्य सार्धैकशततमे जन्मजयन्ती समारोहे तत्र स्मारकरूपेण एकं नाणकविशेषं प्रैषचिटिकां च अनावृतवान् असौ। प्रधानमन्त्रिणा प्रथमस्य बोडोलैंड महोत्सवस्य समुद्घाटनं विहितं। सम्पूर्णं पूर्वोत्तरवर्ति क्षेत्रं तेन भारतस्य अष्टलक्ष्मित्वेन निरूपितं। तेन अत्र सबलमुक्तं यत् बोडो जनानाम् उज्ज्वल भविष्याधारः बोडो शान्तिसहमत्यनुगुणं निर्मितप्रायः इति। झारखंड राज्ये विधानसभायाः प्रथमचरणपरं मतदानं शान्तिपूर्णरीत्या सम्पन्नम्। द्वितीयचरणाय च सर्वदलानि प्रचारकर्मणि संलग्नानि सन्ति। अवधेयं यत् झारखंड राज्ये द्वितीयचरणीयं मतदानं महाराष्ट्रराज्येन सह 20 दिनाङ्के भविष्यति। राजधान्यां दिल्ल्यां वायुगुणवत्तास्तरः सततं निकृष्टश्रेणीं प्राप्नोति। दिल्लीवासिनः एतस्मात् कारणात् श्वासगताः कण्ठवेदनादि समस्याः च सम्मुखीकुर्वन्ति। तत्र अनेकेषु क्षेत्रेषु वायुगुणवत्तासूचकाङ्कः 450 अंकितः जायमानः। संस्कृत भारत्याः अथ केन्द्रीय संस्कृत विश्वविद्यालयस्य संयुक्त तत्त्वावधाने दिल्ली विश्वविद्यालयस्य सत्यवती महाविद्यालये त्रिदिवसीयम् अन्ताराष्ट्रिय संस्कृत विदुषी सम्मेलनं प्रवर्तमानमस्ति। अत्र अनेकाः गणमान्याः विदुष्यः 500 छात्राः शोधार्थिनः च सहभागित्वं भजन्ते। उज्जैननगरे 66तमस्य अखिल भारतीय कालिदास समारोहस्य उद्घाटनसत्रे उपराष्ट्रपतिः जगदीप धनखडवर्यः मुख्यातिथित्वम् अभजत। तेन संस्कृतेः माहात्म्यमत्र सबलं प्रतिपादितम्। अत्रावसरे ऐषमः कालिदास पुरस्काराः अपि प्रदत्तं गताः। भारतीय क्रिकेट दलेन 20-20 प्रारूपान्वितायाः चतुस्पर्धात्मक श्रृङ्खलायाः अन्तिमायां स्पर्धायां दक्षिणाफ्रीकादलं 35 धावनाङ्कैः पराजितम्। एतेन प्रबलविजयेन भारतेन 3-1 इत्यन्तरालेन श्रृङ्खला एषा स्वायत्तीकृता। तिलकवर्मा स्वीयोत्कृष्टप्रदर्शनकारणात् एतस्याः स्पर्धायाः श्रृङ्खलायाः च उत्कृष्टक्रीडकरूपेण सम्मानितः जातः। प्रवाह प्रसारिताः वार्ताः तु अनुभावयन्ति विभावयन्ति च अनेक विषयान्वितान् भावान्। अथ सकलं संसारं हि प्रभावयन्ति यानि कृत्यानि तानि अवश्यमेव सर्वैः प्रशंसनीयानि।
एतेषु एव कृत्येषु प्रत्युत सुकृत्येषु राज्यते अद्वितीयायाः सम्भाषणसन्देशाख्यायाः संस्कृतपत्रिकायाः प्रकाशनसम्पादनादिकर्म। अथ एतमेव विषयं सेतिहासं समीक्षन्तां संस्कृतानुरागिणः भवन्तः एतद्वृत्तविशेषे। संस्कृत भारती संघटनेन सज्जीक्रियमाणा संस्कृत क्षेत्रीया अद्वितीया सर्वथा च प्रतिष्ठिता पत्रिका अस्ति सम्भाषण सन्देशः। 94-1990 सेप्टेम्बर् मासात् अद्यावधि अनवरतं प्रकाश्यमाना एषा पत्रिका मासिकी पत्रिका अस्ति। अस्यां पत्रिकायां विभिन्नाः विचाराः सर्वजनानां कृते यथा रोचेरन् तथा प्रस्तुताः भवन्ति। उदाहरणार्थं बालमोदिन्यां बालकथाः, भाषापाकः इति व्याकरणसम्बद्धविशेषः, पदरञ्जिनी, धारावाहिनी, विभिन्नकथाः, संस्कृतवार्ताः इत्येवं सर्वविधविचाराः अत्र भवन्ति। संस्कृतभाषायाः अध्ययनार्थमपि एषा पत्रिका बहु सहकरोति। अस्माकं देशे विदेशेषु च लक्षशः वाचकाः एतस्याः पत्रिकायाः सन्ति। विशिष्य अमेरिका देशे किञ्चन रीडिंग क्लब् इति कृत्वा प्रतिमासम् अध्ययनरूपेण निरन्तरम् एतां पत्रिकां पठन्ति। वर्तमान काले पत्रिकायाः सम्पादकत्वं निभालयति डॉक्टर जनार्दन हेगड़े वर्यः। सह सम्पादकौ तु डॉक्टर सचिन कठालेः, डॉक्टर सूर्य हेब्बारः च स्तः। मध्ये प्रायः 10 वर्षाणि यावत् डॉक्टर विश्वासः एतस्याः पत्रिकायाः सम्पादकः आसीत्। लेखसङ्कलनाद् आरभ्य पाठकान् यावत् प्रेषणपर्यन्तं सङ्कल्पितः एषः सम्पादकगणः कार्यकर्तारः च प्रतिपदं सावधानतया पत्रिकाकार्यम् अत्र सम्पादयन्ति। विविधप्रभागान्विता एषा मासिकी पत्रिका आबालवृद्धेभ्यः वन स्टॉप मैगजीन् इत्येवं कथ्यते। बहुवर्णयुतया एतया पत्रिकया बहवः अध्येतारः, शिक्षकाः, बालाः, व्यवसायिनः च विश्वस्मिन् लाभान्विताः भवन्ति। एतादृशी पत्रिका अस्माकं सर्वेषां कृते संस्कृतपठनसमये, संस्कृत अभ्याससमये बहु लाभकारिका भवति इति अहं चिन्तयामि। अस्माकं भागे तु तादृशाः अपि जनाः सन्ति ये अत्र अन्यत्र कुत्रापि संस्कृतं न पठितवन्तः। केवलं पत्रिकायाः ग्राहकत्वेन एतत् पठित्वा एव, अत्र किमस्ति तत् पठित्वा एव संस्कृतम् अधिकं सम्यक्तया अधुना वक्तुं शक्नुवन्ति, ज्ञातुं शक्नुवन्ति। सम्भाषणसन्देश.in इत्येतस्मिन् वेब् फलके पञ्जीकृत्य पत्रिकां पठन्तः पत्रिकायाः श्रवणमपि कर्तुं शक्नुवन्ति अध्येतारः। देवनागरी लिप्या सह एषा पत्रिका आङ्ग्ल, कन्नड, गुर्जर लिपिषु अपि उपलब्धा भवति। 22-2000 ध्वनिपत्रिकारूपेण अपि उपलब्धा एषा संस्कृतक्षेत्रीया प्रथमा ध्वनिपत्रिका संवृत्ता। प्रतिस्पन्दः भाद्रपदमासाङ्कः अवाप्तः। मुखपुटे मुद्रितं भगवतः गणेशस्य भावचित्रं सजीवम् अस्ति इति भाति। तृणावलम्बनात् समृद्धिः इति सम्पादकीयं बहु समीचीनं कालोचितं च। अहिफेनः इति शब्दस्य पर्यायशब्दाः भङ्गा, स्त्री। पत्रिका एषा नूनमेव भाषाप्रेमिणां ज्ञानवर्धनेन, भाषाभ्यासेन च सह अधिविश्वम् अद्वितीयरीत्या संस्कृतं प्रसारयति। अथ एषा संस्कृतध्वनिसमलङ्कृता पत्रिका निखिलमपि जगत् गुञ्जितं गुञ्जायितं च कुर्यात् सदा सर्वदा सर्वथा च। गवीषद्विवेदिविहितं वार्तावलीवृत्तं डीडी न्यूज़। संस्कृतं सुस्थितं स्याद् न चतुर्दिशमात्रमेव प्रत्युत दशदिशम् अहर्निशं च इति सकल संस्कृतानुरागी कामना। एतामेव विशेषकामनानुगुणं तृतीया प्रभागे संवादातिथिः अस्ति संस्कृतेतरः।
परं संस्कृतसम्प्रसाराय च समर्पितजीवनः कार्यकर्ता। कः अस्ति असौ संस्कृतप्रचारानुरक्तः उपयुक्तः च स नारायणदत्तः अतिथिविशेषः अवलोकयामः अत्र। नमोस्तु सकलेभ्यः संस्कृतानुरागिभ्यः दर्शकेभ्यः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः संस्कृतानुरागी, यः सम्भाषणसन्देश नाम पत्रिकायाः सह सम्पादकः अस्ति। अथ असौ भारतीयज्ञानपरम्परायाः अपि विशिष्टः कश्चन प्रसारकः। तावत् अहं डॉक्टर सचिन कठाले वर्यस्य स्वागतं करोमि वार्तावल्याः साक्षात्कारक्रमे। तत्र सम्भाषणसन्देशपत्रिकायाः तत्र सह सम्पादकत्वमपि भवान् बिभर्ति। अहं ज्ञातुकामः यत् एतस्य नाम पत्रिकायाः तत्र एतस्याः पत्रिकायाः किमस्ति ऐतिह्यम् अथ पत्रपत्रिकानां विशेषतः संस्कृतपत्रपत्रिकाणां तत्र ऐतिह्यविषये भवान् संक्षिप्य यदि वदेत्। 1981 वर्षे संस्कृतस्य आन्दोलनम् आरब्धम्। वस्तुतः तस्य आन्दोलनस्य मूलं पत्रिकायाः चिन्तनमासीत् इति इतिहासरचयितारः ज्येष्ठाः वदन्ति। काचित् पत्रिका करणीया, यस्याः पत्रिकायाः आधारेण समाजे सर्वत्रापि संस्कृतं गच्छेत् इति। किन्तु पठितारः के इति प्रश्नः आसीत्। यतोहि सामान्यः जनाः संस्कृतं न जानाति स्म। विद्वांसः ये जानन्ति ते तेषां भाषाम् अन्ये अवगन्तुं न शक्नुवन्ति स्म कठिनत्वात्। अतः सरलेन संस्कृतेन काचित् पत्रिका करणीया इति चिन्तितम् आसीत्। किन्तु तदानीन्तनकाले आदौ भाषायाः प्रचारः भवतु, पठितॄणां निर्माणं भवतु, अनन्तरं पत्रिकायाः आरम्भः भवतु इति ज्येष्ठाः समाजचिन्तकाः सूचितवन्तः। अतः प्रायः 13 वर्षाणि चिन्तनस्य आरम्भानन्तरं पत्रिकया स्वीकृता। 81 सामान्यतया वर्षे चिन्तनस्य आरम्भः जातः स्यात्। सेप्टेम्बर् मासे 94 वर्षे पत्रिकायाः आरम्भः जातः। तन्नाम गतमासद्वयात् पूर्वम् एषा पत्रिका 30 वर्षीया जाता अस्ति। अतः सरलेन संस्कृतेन गृहस्य अथवा समाजस्य सर्ववयोमतां जनानां पठनयोग्यता यथा स्यात् तथा पत्रिका एषा तदा आरब्धा। इदानीमपि अत्यन्तम् आनन्देन सन्तोषेण च वक्तुं शक्नुमः, गतेषु 30 वर्षेषु एकमपि अपवादं विना निरन्तरं प्रतिमासम् एषा पत्रिका प्रकाशिता अस्ति, प्रकाश्यमाना अस्ति। अपूर्णा अङ्कः अथवा संयुक्त अङ्कः अपि एतस्याः पत्रिकायाः कदापि न आसीत्। समग्र अङ्कः सर्वदापि प्रकाशितः इति स्वाभिमानम् उद्घोषयितुम् इच्छामः। यथा चन्दमामा इत्यादि पत्रिकाः तत्र पूर्वम् आसन्, तर्हि नाम सम्भाषणपत्रिकायाः तु सर्वत्र प्रसारः अस्ति, संसारे अपि नाम भारते तु अस्ति एव, विदेशेषु अपि अस्ति। तर्हि नाम तादृशान् प्रकल्पान् भवान् तत्र कथं चिनोति, कथं वीक्षते वा? एकं तु संस्कृतक्षेत्रं पत्रिकादृष्ट्या बहु समृद्धमस्ति। तद् सामान्यतया सर्वेपि जानन्तः स्युः। मम ज्ञानानुगुणं प्रायः 70 समीपसंख्या गच्छति संस्कृतपत्रिकाणां। काश्चन पत्रिकाः मासिक्याः, वार्षिक्याः, अर्धवार्षिक्याः, त्रैमासिक्याः एवं विभिन्नपत्रिकाः यथा चन्दमामा भवता उल्लिखितं, दुर्दैवेन सा पत्रिका इदानीम् अस्तित्वं न आवहति। किन्तु बहूनि वर्षाणि यावत् तया पत्रिकया संस्कृतक्षेत्रस्य संस्कृतेन सेवा कृता। भाषादृष्ट्या अपि अत्यन्तं परिष्कृता पत्रिका इति उच्यते स्म चन्दमामा विषये। तैः क्रियमाणः पौराणिककथानां सङ्ग्रहः, विषयस्य प्रतिपादनं नितरां पूज्यं, संशयः एव नास्ति। किन्तु रसना अस्ति अथवा भारती अस्ति, रावणकाननम् इति एका पत्रिका अस्ति, संस्कृतभवितव्यम् इति अस्ति, सुधर्मा इति अस्ति। एवं यदि गणनां कुर्मः संस्कृतक्षेत्रे विद्यमानपत्रिकाणां, तर्हि 70 समीपं सा संख्या अवश्यं गच्छति। तत्तत् पत्रिकायाः केचन निर्दिष्टः विषयाः सन्ति। तं विषयम् आश्रित्य पत्रिकाः ते प्रवर्तयन्ति। सापि उत्तमा संस्कृतसेवा एव, संशयः नास्ति। गात्रं लघु वा बृहत् वा, तस्य प्रसारः अल्पस्थाने वा महत्स्थाने वा, सः अपरः विषयः इति चिन्तयामि। किन्तु सर्वेपि एते पत्रिकासञ्चालकाः
महान्तं परिश्रमं कृत्वा संस्कृतं जनान्तरं प्रति प्रापयन्तः सन्ति, अतः ते निश्चयेन अभिनन्द्याः सन्ति इति वयं चिन्तयामः। सत्यम्। आधुनिकयुगीनाः वयम्, अतः प्रविधिः अपि तत्र अत्याधुनिकः जायमानः अस्ति। सम्भाषणसन्देशे तावत् मन्ये संस्कृतानुरागिणः येऽपि सन्ति, अस्मादृशाः भवादृशाः वा अन्येपि, ते सर्वे नाम वीक्षमाणाः सन्ति। तत्र ते वीक्षन्ते यत् कथमिव संस्कृत नाम सम्भाषणसन्देशे ध्वन्यङ्कनादीनामपि व्यवस्था नाम पत्रिकायाम् इदानीं जायमाना अस्ति। तस्य विषये भवान् कृपया विशदयति यत् कथमिव एतस्य तत्र प्रस्फुटनं जातम्, अथवा तत्र याचना आगता वा, अथवा स्वयमेव भवद्भिः स्वीकृतम् एवम्? एतं प्रश्नं यदि भवान् न पृष्टवान् स्यात् तथापि अहं साग्रहम् उक्तवान् अभविष्यम्। वस्तुतस्तु संस्कृतक्षेत्रे श्रवणार्थं वस्तूनि नोपलभ्यन्ते। ध्वनिपत्रिका संस्कृतक्षेत्रस्य एकमात्र ध्वनिपत्रिका सम्भाषणसन्देशः अस्ति। अन्य कुत्रापि ध्वनिपत्रिका नास्ति। ऑडियो बुक्स् इति रूपेण पुस्तकानि बहूनि स्युः, ध्वनिपत्रिका तु न कापि अस्ति इति एकः विषयः। तदतिरिच्य एषा पत्रिका ई बुक् रूपेण अपि अस्ति, जालपुटे उपलभ्यते, तेन सह सर्चेबल कंटेंट मध्ये अपि उपलभ्यते। तत्र विशेषः एका एव पत्रिका एकस्मिन्नेव स्थाने चतस्रुभिः लिपिभिः उपलब्धा अस्ति। केवलम् एकं क्लिक् करोतु, सा समग्रा पत्रिका संस्कृततः इंग्लिश अथवा संस्कृततः कन्नडम् अथवा संस्कृततः गुजराती इति लिपि चतुष्टये एक क्लिक् मध्ये उपलब्धा भवति। एतत् तन्त्रं तु समग्रे विश्वे कस्यामपि पत्रिकायां नास्ति। अस्माकं स्वप्नः अस्ति सर्वासु अदेवनागरी लिपिषु एषा पत्रिका उपलब्धा भवेत्। प्रायः वर्षद्वये वयं तत् साधयामः। श्रमसाध्यं धनसाध्यं च तत्, किन्तु कुर्मः। बहवः जनाः देवनागरीं पठितुं न शक्नुवन्ति, कष्टम् अनुभवन्ति। ते सन्देशं तु पठन्तु, अतः तया धिया अस्माभिः तत् क्रियमाणमस्ति। ध्वनिपत्रिका विशिष्यते, लिप्यन्तरेण पठनयोग्यता अपि तस्याः पत्रिकायाः विशिष्यते। सर्वमेतद् अस्माकं जालपुटे उपलभ्यते। अवश्यं सर्वैः श्रोतव्यं, तस्य आनन्दः अनुभोक्तव्यः इति सहसम्पादकत्वेन तत् निवेदयितुम् इच्छामि। अस्तु। अन्तिमः मम प्रश्नः यत् भाषायां संस्कृतभाषायां वस्तुतः तत्र सरलता मानकता च इति तत्र युग्मद्वयम् इदानीं प्रसिद्धिम् आप्नोति। अहं तत्र विभावयामि यत् वस्तुतः नाम यः संस्कृतं जानाति तदर्थं तु सरलता अपि मानकता अपि तत्रैव तत्र अन्तर्हिते भवतः। तर्हि भवान् कथमिव तत्र वीक्षते, अथ भवान् उपसम्पादकत्वात् अथ नाम संस्कृतानुरागित्वात् कथमिव भावयेत् यत् सरलता मानकता च कथं संरक्षति भवान्, अथवा इतोपि किमपि परिष्कृतस्वरूपं तत्र भवता आनेतव्यमस्ति परन्तु सरलता कारणात् किमपि तत्र शैथिल्यं भवति इति? न, तथा तु नास्ति। वस्तुतः मम अपेक्षया अपि अत्र तपः अस्ति मान्यस्य जनार्दन हेगडे महोदयस्य। अस्याः पत्रिकायाः सम्पादकः सः एव। तस्य प्रतिनिधिरूपेण अहं केवलम् अत्र मुखरः अस्मि। वस्तुतः एतत् सर्वं तेनैव उच्यमानम् अस्ति इति भवद्भिः भाव्यताम्। सः तु एतस्मिन् विषये अत्यन्तं परिश्रमशीलः। आगतं वस्तु यदि उत्तमम् अस्ति, प्रकाशनयोग्यम् अस्ति, तर्हि तस्य समग्रं कायाकल्पं कृत्वा सः प्रकाशयितुम् इच्छति। भाषादृष्ट्या केवलं न, तस्य सरलता यथा भवता उक्तं सोऽपि अंशः तत्र गृह्यते। अपरं पठितॄणां सौकर्यं यथा वर्धेत तया दृष्ट्या सः समग्रमपि परिश्रमं कर्तुम् इच्छति, करोति च प्रतिमासम्। अतः तस्य अत्र परिश्रमः सुमहान् अस्ति। ततः मध्यकाले प्रायः 10 वर्षाणि डॉक्टर विश्वास महोदयः अपि पत्रिकायाः सम्पादकः आसीत्। अतः एताभ्यां द्वाभ्याम् एषा पत्रिका तथैव अग्रे आनीता, यत्र सरलत्वं मानकत्वं च रक्षितं स्यात्। तावन्मात्रं न, नूतनानां पदानां सृष्टिः अपि एतस्याः पत्रिकायाः कश्चन विशेषः अस्ति। एतस्मिन् विषये यदा कदाचित् चर्चा चिन्तनं जातं, प्रायः 5,000 नूतनः शब्दः वा शब्दप्रयोगः सन्देशेन एतावत्सु 30 वर्षेषु समाजाय दत्तः स्युः इति अहं भावयामि। कठिनता मा भवतु, किन्तु सरलता शुद्धतया सह आश्रिता भवतु इति विषये
सम्पादकीयः गणः नैर्भर्यम् अवश्यं दर्शयति तेनैव एतस्याः पत्रिकायाः स्वागतं भवति। किन्तु क्वचित् केचन विषयाः भवन्ति, यथा तत्र भाषापाकः इति एकः भागः अस्ति, तत्तु व्याकरणसम्बद्धः। तत्र सरलमानकतायाः विषये बहु नैर्भर्यं न दृश्यते, यतोहि शास्त्रीयानि एव वाक्यानि तत्र वक्तव्यानि भवति बहुधा। अतः यत्र यत्र शक्यं तत्र तत्र सरलमानकसंस्कृतम् आश्रीयते, अन्यथा तु यथाक्रमं वयम् अग्रे गच्छन्तः स्मः। बहुशः धन्यवादाः महोदय। मन्ये तत्र भवतः प्रयासैः अथवा भवादृशानां प्रयासैः संस्कृतसम्भाषणपत्रिकायाः उत्तरोत्तरं प्रगतिः भवेत् इति अहं विभावयन् अत्र भवन्तं तत्र धन्यवादान् विज्ञापयामि। नमो नमः। सरल मानक संस्कृतेन संस्कृत पत्रिका विषयकः अथ विविध विषय समन्वितः संवादक्रमः एषः अत्यन्तं प्रभावी उपयोगी च संजातः। अतः परं कार्यक्रमे अग्रे सरामः। अथ प्रस्तुमः मनोरञ्जकं प्रभागं संस्कृत संगीत निर्झरी रूपं। दर्शकाः जानन्ति एव भवन्तः यद् बालदिवसः अनतिचिरमेव देशेन आचरितः। तर्हि बालान् आलक्ष्य एव भवेत् अद्य संस्कृत संगीतमयी प्रस्तुतिः। तथैव भवतु। अत्र अवलोकयन्तु रेलयानम् इत्येतस्याः संस्कृतरचनायाः सुमधुरबालस्वरसमन्वितां सुन्दरीं प्रस्तुतिम्। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। सन्ति बहूनि स्थानानि सन्ति बहूनि द्वाराणि यानं याने यानानि विविधानि वै यानानि। सन्ति बहूनि स्थानानि सन्ति बहूनि द्वाराणि यानं याने यानानि विविधानि वै यानानि। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। क्रीडाहसनं बालानां कथाकलापं वृद्धानां विविधजल्पनं युवकानां कथनं कथने कथनानि यानि भवन्ति विपुलानि। क्रीडाहसनं बालानां कथाकलापं वृद्धानां विविधजल्पनं युवकानां कथनं कथने कथनानि यानि भवन्ति विपुलानि। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। रेलयानं रेलयानं शीघ्रं चलति रेलयानं नगरं नगरे नगराणि गमयति यानं सर्वाणि। मनोमोदकर्याः प्रस्तुतेः अनन्तरम् आसन्ना अधुना प्रस्तुति समापन वेला। तत्र भवन्तः सविनयं पौनः पुण्येन प्रार्थ्यन्ते यद् एतस्मै संस्कृतकार्यक्रमाय स्वप्रतिक्रिया परामर्शादिकं च अवश्यं निर्दिष्टेषु सङ्केतस्थलेषु विलिख्य प्रेषयन्तु। अस्मान् च आदिशन्तु वार्तावल्याः प्रभागार्थं नूतनसामग्री जातस्य अन्वेषणाय सम्पादनाय च। भूयात् भवतां नः च शं शिवं शुभमपि। नमो नमः।